ओंकारबिंदुसंयुक्तं नित्यं ध्यायन्ति योगिनां कामदं मोक्षदं तुभ्यं ओंकाराय नमो नमः। गुरु ब्रह्मा गुरुर्विष्णु गुरुदेव महेश्वर गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। ध्यानमूलं गुरोर्मूर्तिः पूजामूलं गुरोर्पदं मंत्रमूलं गुरोर्वाक्यं मोक्षमूलं गुरोर्कृपा। मन्नाथ श्री जगन्नाथ मद्गुरु श्री जगद्गुरु मदात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। जंदारु ब्रह्ममूर्ति प्रणवतनुधरं सर्ववेदान्तसारं भक्तानां कल्पवृक्ष भवजलतरणी सर्वतत्त्वानुतत्त्वं योगिनां हंसतत्त्वं हरिहरनमितं श्रीपति वैष्णवानां शैवानां भैरवश्च पशुपतिः परमशक्तितत्त्वं च शाक्तं बौद्धानां बुद्धसाक्षात् ऋषभजतिवर जैनसिद्धान्तसारं तं देव पातु नित्यं कलिकलुषहरं नीलशैलाधिनाथम्। अथ श्रीमद्भागवत महापुराणं चतुर्थस्कन्ध अथ एकादश अध्याय। युद्ध बंद करिबा पाई ध्रुवंकु स्वयंभुव मनुंक परामर्श। नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवं। निगमकल्पतरोर्गलितं फलं सुखमुखादमृतं द्रवसंयुतं पिबतं भागवतं रसमालयं मुहुर्मुहुः रसिका भुवि भावुका। मैत्रेय उवाच निशम्यो गलताम् एवं ऋषीणां धनुषि ध्रुवः सन्दग्धेस्त्रम् उपस्पृश्य जन्नारायणनिर्मितं सन्धीयमानो एतस्मिन् मायागुह्यकनिर्मिता क्षिप्रं विनेशुर्विदुर क्लेशाज्ञानोदये यथा तस्यार्थशास्त्रं धनुषि प्रयुञ्जतः सुवर्णपुङ्खा कलहंसवातसः विनिःसृता आविविशुर्द्विषद्बलं यथा वनं भीम रवाहिकुण्डिनः तैस्तिग्मथारैः प्रधने शैलीमुखैरितस्ततः पुण्यजना उपद्रुता तमभ्यधावन् कुपिता उदायुधा सुपर्णमुन्नद्धफणा इवाहयः सतान् पृषत्कैरभिधावतो मृदे निकृत्तबाहुर्शिरोधरोदरान् निनाय लोकं परमर्कमण्डलं व्रजन्ति निर्भिद्य जमुर्ध्वरे तथा तान् हन्यमानानभिभिक्ष्य गुह्यकान् न नागसच्चित्ररथेन भुरिश पौत्तानपादिं कृपया पितामहो मनुर्जगादोपगतः सहर्षिभिः। मनुरुवाच अलं वत्सातिरोषेण तमोद्वारेण पाप्नुना येन पुण्यजनानेतान् अवशिष्य मनागसः नास्मत्कुलोचितं तात कर्मत्स्तत् विगरीततं बोधो युधपदेवानाम् आरब्धस्ते कृतयिनसाम्
नन्वे कस्यापराधेन प्रसंगात् भोगो हता भ्रातुर्विधाभितप्तेन त्वयाङ्ग भ्रातृवत्सल नायं मार्गो हि साधूनां ऋषिकेशानुवर्तिनां जदात्मानं परागृह्य पशुवत् अद्भुतवैशसम् सर्वभूतात्मभावेन भूतावासं हरिं भवान् आराध्यापदुराराध्यं विष्णुस्तत्परमं पदम् स त्वं हरैरनुज्ञातं सत्पुंसामपि संवतः कथं त्ववद्यं कृतवान् अनुशिक्ष्यन् सतां व्रतम् तितिक्षया करुणया मैत्र्या च किलजन्तुषु समत्वेन च सर्वात्मा भगवान् सम्प्रसीदति सम्प्रसन्ने भगवति पुरुषः प्राकृतैर्गुणैः विमुक्ता जीवनिर्मुक्तो ब्रह्मो निर्वाणमुच्यते भूतैः पञ्चभिभारब्धैर्जोषित् पुरुष एव हि तयोर्व्यवायात् सम्भूतिर्जोषित् पुरुषयोरिह एवं प्रवर्तते सर्ग स्थितिसंयम एव च गुणव्यतिकरात् राजन् मायया परमात्मना निमित्तमात्रं तत्रासीत् निर्गुणपुरुषरसव व्यक्ताव्यक्तम् इदं विश्वं यत्र भ्रमति लोहवत् स खल्विदं भगवान् कालशक्त्या गुणप्रवाहेण विभक्तबीर्यः करोत्यकर्तैव निहन्त्य हन्ता चेष्टा विभुग्न खलु दुर्विभाव्या स अनन्तं तं कर कालो नादिरादिकृतव्यय जनं जनेन जनयन् मारयन् मृत्युनान्तकम् न वै स्वपक्षस्य विपक्ष एव वा परस्य मृत्योर्विशतः समं प्रजा तं धावमानम् अनुधाव्यन्तं निशा यथा रजांसि नळीशनीलं भूतसङ्घा आयुषोऽपचयं जन्तुस्तथैवोपचयं विभु उभाभ्यां रहितः स्वस्थो दुष्टश्च विदधात्यसौ केचित् कर्म वदन्त्येनं स्वभावम् अपरे नृप एकेकालं परे दैवं पुंसः काममुता परे अव्यक्तस्याप्रमेयस्य नानाशक्त्युदयश्च च न वै चिकीर्षितं तात को वेदाथ स्वसम्भवम् न चैते पुत्रक भ्रातुर्हन्तारो धनदानुगा विसर्गादानयोस्तात पुंसो दैवं हि कारणम् स एव विश्वं सृजति स एवावतिहन्ति च अथापि अनहङ्कारान् न जाज्यते गुणकर्मभिः एष भूतानि भूतात्मा भूतेषु भूतभावनौ स्वशक्त्या मायया युक्तः सृजत्यत्ति च पाति च तमेव मृत्युम् अमृतं तात दैवं सर्वात्मलोपे हि जगत्परायणम् यस्मै बलिं विश्वसृजो हरन्ति गावो यथा वै नसिदामजन्त्रिताः यः पञ्चवर्षो जननीं त्वं विहाय मातुः पत्न्या वतसा भिन्नमर्मा वनं गतस्तपसा प्रत्यगक्ष्यम् आराध्य लेभे मूर्ध्नि पदं त्रिलोक्या तं एनं मुङ्गात्मनि मुक्तविग्रहे व्यपाश्रितं निर्गुणमेकाक्षरम् आत्मानम् अन्वेच्छ विमुक्तमात्मभूत् यस्मिन्निदं भेदमसत्प्रतीयते तं प्रत्यगात्मनि तदा भवत्यनन्त आनन्दमात्र उपपन्न समस्तशक्तौ भक्तिं विधाय परमां शनकैरविद्या ग्रन्थिं बिभत्स्यसि ममाहमिति प्ररूढम् सञ्जक्ष रोषं भद्रं ते प्रतीपं श्रेयसां परं श्रुतेन भूयसा राजन् गदेन यथामयम् येनोपसृष्टात् पुरुषाल्लोक उद्विजते वृतं न विदुस्तद्वशं
गच्छेत् इच्छन्नभयमात्मनः हेळनं गिरिशभ्रातुर्धनदस्य त्वया कृतं जज्जघ्नीवान् पुण्यजनान् भ्रातृघ्नानीत्यमर्षितः तं प्रसादय वत्सासु सन्नत्या प्रश्रयोक्तिभिः न यावत् महतां तेजः कुलं लोभी अभिविश्यति एवं स्वायंभुव पुत्रम् अनुशास्य मनोर्ध्रुवं तेनाभिवन्दितः साकं ऋषिभिः स्वपुरं जयौ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे 11 भीमस्यापि ऋणे भङ्गो मुनेऽपि मतिभ्रमं जति शुद्धम् अशुद्धं वा मम दोषः न विद्यते। श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु।